नमो नमः। मम नाम गीताञ्जलि मल्लिक। अहं श्री सदाशिवपरिसरस्य शिक्षाशास्त्रीविभागस्य चतुर्थसत्रादि पठामि। अद्य मम विषयः अस्ति पर्यावरणशिक्षायाः अर्थः, स्वरूप, आवश्यकता च। आदौ पर्यावरणस्य अर्थः। पर्यावरणम् इति शब्दः द्वयोः शब्दयोः संयोगेन निष्पद्यते। परि तथा आवरणम् इत्थं पर्यावरणं। तस्य तात्पर्यं भवति परितः आवरणं। मानवं परितः यत् सामाजिक, सांस्कृतिक, भौगोलिक, प्राकृतिक वातावरणं च वर्तते तदेव भवति पर्यावरणम्। आङ्ग्लभाषायाः पर्यावरणम् एन्वैरन्मेण्ट् इति शब्दस्य प्रयोगः क्रियते। एन्वैरन्मेण्ट् इति शब्दस्य शाब्दिक अर्थः भवति एन्वैरन्मेण्ट्। तस्य अर्थः भवति इन् सर्कल् तथा आवरणम् एवं मेण्ट् इत्यस्य अर्थः भवति आल् अरौण्ड् वा सर्वतः। अतः संक्षेपेण वक्तुं शक्यते परितः आवरणम् एव पर्यावरणम् इति। एन्वैरन्मेण्ट् इति शब्दः एन्वलप् शब्दस्य पर्यायः अपि वर्तते। अतः निष्कर्षरूपेण वक्तुं शक्यते तत् पर्यावरणं येन मानवाः प्रत्यक्ष अप्रत्यक्षरूपेण प्रभाविताः भवन्ति। मानवं परितः भौतिक, सामाजिक, सांस्कृतिक, प्रत्यक्षम् अप्रत्यक्षं वा यद् आवरणं दृश्यते तदेव पर्यावरणम् इति। मानवेन सह पर्यावरणस्य साक्षात् सम्बन्धः वर्तते, येन विना मानवजीवनस्य कल्पना एवं नैव कर्तुं शक्यते। अनन्तरं पर्यावरणस्य परिभाषा। इजे रॉस महोदयानुसारं पर्यावरणम् एका बाह्यशक्ति वर्तते या मानवं प्रभावयति। एन्वैरन्मेण्ट् इज एन एक्स्ट्रा फोर्स व्हिच अफेक्ट द ऑर्गेनिज्म। अनन्तरं हेनरी महोदयानुसारं परिवर्तनस्य प्रतिनिधिरूपाणि तत्त्वानि पर्यावरणम् अर्थेन प्रयुक्तानि सन्ति। अनन्तरं एजे टान्स्ले मतानुसारं पर्यावरणं तासां सर्वासां दशानां योगः वर्तते यासु जीवः विकासं करोति। अनन्तरं पर्यावरणशिक्षायाः अर्थः। जगतः स्रष्टरूपेण ईश्वरः प्रसिद्धः। ईश्वररूपेण सुविशालस्य जगतः निर्माणं विहितम्। अस्मिन् जगति सर्वविध प्राकृतिक सौन्दर्ययुक्ता वसुन्धरा विराजते। अत्र नानाविधाः वृक्षाः, पुष्पाणि, पर्वताः, नद्यः, जीवाः, जन्तवश्च सन्ति। प्रकृतौ एतेषु परस्पर ऐक्यभावः स्थापितः वर्तते, यां विना जीवनं कल्पनम् एव नैव कर्तुं शक्यते। पृथिव्यामेव पादपाः, वृक्षाश्च समुत्पद्यन्ते ये प्राणिनः जीवन्ति। साम्प्रतिककाल औद्योगिककालः भवति। अस्मिन् औद्योगिककाले मानवाः बहूनि औद्योगिककार्याणि कुर्वन्ति, येषां सञ्चालनाय विविधप्रकारकाणां खनिजपदार्थानाम् उपलब्धिः अपेक्षिता भवति। एतानि रत्नानि पृथिव्यां भूगर्भे एव प्राप्यते। अत एव पृथिव्याः एकनाम रत्नगर्भा इति। एतानि प्राकृतिकसंसाधनानि प्रकृतौ पर्याप्तमात्रायां विद्यन्ते। यदि मानवः एतेषाम् उपयोगः स्वीय अपेक्षिता आवश्यकता कृते करोति तर्हि एतानि संसाधनानि कदापि विफलं नैव भविष्यन्ति। अनन्तरं पर्यावरणशिक्षायाः आवश्यकता भवति। पर्यावरणस्य समस्यानाम् अवबोधनाय पर्यावरणशिक्षायाः आवश्यकता वर्तते। अनियोजितजनसङ्ख्यावृद्धेः विरोधं निधाय प्राकृतिकसन्तुलनस्य न्यूनीकर्तुं पर्यावरणशिक्षायाः आवश्यकता भवति। ग्रहेषु पृथिवी एकः तादृशः ग्रहः यत्र
यत्र जीवनं सम्भवति अतः पृथ्वीग्रहस्य संरक्षणाय पर्यावरणशिक्षायाः आवश्यकता वर्तते। प्राकृतिकसंसाधनानां समुचितप्रकारेण उपयोगाय पर्यावरणशिक्षायाः आवश्यकता वर्तते। वायुप्रदूषणस्य जलप्रदूषणस्य ध्वनिप्रदूषणस्य च न्यूनीकरणाय पर्यावरणशिक्षायाः आवश्यकता वर्तते। पर्यावरणसम्बन्धितनैतिकदायित्वानाम् अवबोधनाय पर्यावरणशिक्षायाः आवश्यकता वर्तते। विद्यार्थिभिः प्रदूषणानां तथा तेषां कारकाणां ज्ञानप्रदानाय तस्य आवश्यकता वर्तते। औद्योगिकवैज्ञानिकविकासाय नियोजितरूपेण उपयोगाय पर्यावरणशिक्षायाः आवश्यकता वर्तते। सर्वोपरि पर्यावरणस्य महत्त्वविषये जागरूकताय समुत्पादनाय पर्यावरणशिक्षायाः आवश्यकता वर्तते। पारिस्थितिकज्ञानाय तत्सम्बन्धसमस्यानाम् उपचाराय च पर्यावरणशिक्षायाः अपेक्षिता।